ಮುನಿತ್ರಯಂ ನಮಸ್ಕೃತ್ಯ ತದುಕ್ತಿಃ ಪರಿಭಾವ್ಯ ಚ ವೈಯಾಕರಣ ಸಿದ್ಧಾಂತ ಕೌಮುದೀಯಂ ವಿರಚ್ಯತೆ. पूर्वं अत्र द्वित्वप्रकरणम् आरब्धम्. अनचिचा इति सूत्रेण द्वित्वं भवति उत न भवति, भवति न भवति इत्यादि चिन्तनं कृतवन्तः. एवञ्च प्रासङ्गिकतया कुत्र द्वित्वं भवति कुत्र न भवति इत्यादिकं वक्ति. तत्र अग्रे वर्तते सूत्रं नादिन्याक्रोशे पुत्रस्य इति. नादिन्याक्रोशे पुत्रस्य अत्र नादिनि आक्रोशे पुत्रस्य इति त्रिपदात्मकं सूत्रं वर्तते. अस्य सूत्रस्य अयम् अभिप्रायः पुत्रशब्दस्य न द्वे स्तः आदिनि शब्दे परे आक्रोशे गम्यमाने इति अयं सूत्रार्थः. अर्थात् अत्र न द्वे स्तः इति तु अचोरहाभ्यां द्वे इत्यस्ति सूत्रम्. तेन सूत्रेण द्वे इत्यनुवर्तते. यरः यरोनुनासिके यरोनुनासिके इत्यनेन यरः इत्यपि अनुवर्तते. एवञ्च अत्र आक्रोशः इत्यस्ति शब्दः. आक्रोशः इति आक्रोश इति शब्दस्य निन्दा इत्यर्थः. निन्दा अर्थात निंदा नाम भर्त्सनम इति वदन्ति खलु. भर्त्सनम डांटता है वो बोलते हैं ना, वो निंदा. तस्य गम्यमाने आक्रोशे गम्यमाने यदा आक्रोशः तत्र भवति तस्य स्थितिः भवति आक्रोशस्य तदा द्वित्वं न भवति इत्यभिप्रायः. अत्र पश्यतु पुत्र इति शब्दस्य इत्युक्तवन्तः. पुत्रशब्दस्य पुत्र इति शब्दस्य पुत्र इत्यत्र यद्यपि केन सूत्रेण अत्र द्वित्वं प्राप्तं निषेधः क्रियते अनेन सूत्रेण, परन्तु निषेधः तदा एव समीचीनं भवति यदा प्रसक्तिः वर्तते चेत् निषेध प्रसक्तस्यैव निषेधः न तु अप्रसक्तस्य इति. अतः पुत्र शब्दस्य प्रथमं द्वित्वं केन सूत्रेण प्राप्तम् इति पृष्टे तत्र पश्यतु पुत्र इत्यस्ति शब्दः. अत्र अनेन सूत्रेण अर्थात् अनचिचा इति सूत्रेण द्वित्वं भवति वा इति पश्यतु. अनचिचा इति सूत्रेण पुत्र इत्यस्ति. पुत्र इति पुत्र इत्यत्र अचपरस्य यरः द्वे वा स्तः न तु अचि इत्युक्तवन्तः. न तु अचि इत्युक्तवन्तः. अनेन सूत्रेण द्वित्वं भवति वा न वा इति पृष्टे अनेन सूत्रेण अत्र अचः नाम पु इत्यत्र पकारोत्तर उकारः. तस्मात् परे विद्यमानः अचपरस्य यरः नाम यर्वर्णः नाम तकारः. तकारः तस्मात् परे रेपः वर्तते न तु अचि. एवं खलु. रेपः वर्तते न तु अचि. तथा च तेन सूत्रेण द्वित्वं प्राप्तं वर्तते. तेन सूत्रेण प्राप्तं वर्तते. तथा च अत्र प्राप्तस्य निषेधः क्रियते. नादिन्याक्रोशे पुत्रस्य इति. पुत्रशब्दस्य न द्वे स्तः आदिनि शब्दे परे आक्रोशे गम्यमाने. तस्य उदाहरणं भवति पुत्रादिनि त्वमसि पापे. अत्र
कश्चन पतिः वर्तते, पतिः पत्नीं प्रति वदति, सः पत्नीं प्रति सः वदति। यदा पत्नी पुत्रस्य सर्वदा अपि भर्त्सनं करोति चेत्, ताडनादिकम् अथवा भर्त्सनादिकम् इत्यादिकं करोति, तदा भर्ता तां दृष्ट्वा एवं भर्त्सनं करोति। पुत्रादिनी त्वमसि पापे। आदिनी इत्युक्ते किं भक्ष्यसि, भक्षणं करोति पुत्रस्य इति। आदिनी अदभक्षणे इति धातुः। पुत्रस्य अदनम् एव करोति भवती इति तस्य मनसि तादृशकोपः वर्तते। तथा च तत्र किं भवति, पुत्रादिनी त्वमसि पापे, पापे भवती पुत्रस्य अदनमेव करोति वा, भक्षणमेव करोति वा भवती इति तत्र भर्त्सनं करोति। तथा च तत्र किं वर्तते, आक्रोशस्य स्थितिः वर्तते, आक्रोशे गम्यमाने। तदा पुत्रशब्दस्य आदिनी शब्दे परे द्वित्वं न भवति इत्युक्तवन्तः। अतः तत्र द्वित्वं न भवति इत्यभिप्रायः। एवं परन्तु तत्र दलकृत्यचिन्तनं करोति, आक्रोशे किम् इति। आक्रोशे किम् अर्थात् पुत्रशब्दस्य आदिनी शब्दे परे न द्वेस्तः इत्येव अलम्। कुतः आक्रोशे गम्यमाने इति चेत् तत्र वदति, तत्त्वकथने द्विर्वचनं भवत्येव इति। तत्त्वकथने तु द्विर्वचनं भवत्येव। तत्त्वकथने इत्युक्ते इदानीम् उदाहरणार्थं पश्यामः। उदाहरणार्थं पुत्रादिनी सर्पिणी इति। पुत्रादिनी सर्पिणी इति। सर्पिणी वर्तते खलु, सर्पिणी। सा सर्पिणी किं करोति, प्रथमतः अंडादिकं प्रतिष्ठाप्य स्वाण्डं स्वयमेव भक्षति। स्वाण्डं स्वयमेव भक्षति, भक्षणं करोति। अर्थात् स्वाण्डं स्वयमेव भक्षयति। अर्थात् प्रथमतः सा सर्पिणी किं करोति, स्व अंडस्य प्रतिष्ठापनं यदा करोति तदा स्व अंडं स्वयमेव भक्षयति। अर्थात् तस्य स्वभावः वर्तते तादृशः। स्वाण्डस्य भक्षणं स्वयमेव करोति, स्वभावः। तत्र तत्त्वकथनं वर्तते, आक्रोशः नास्ति। कुतः आक्रोशः, कुतः तत्र तस्य स्वभावः एव तादृशः। अतः पुत्रादिनी सर्पिणी इत्यत्र सर्पिणी तावत् किं करोति, स्व अंडं स्वयं भक्षयति। अतः तत्र आक्रोशः नास्ति। अतः यत्र आक्रोशः नास्ति, पुत्रादिनी सर्पिणी, सर्पिणी तावत् सर्वदा अपि स्वाण्डं स्वयमेव भक्षयति, तत्र नास्ति आक्रोशः इति सर्वेपि जानन्ति। अतः तत्र आक्रोशस्य गमनं नास्ति। आक्रोशस्य गम्यमानम् अर्थात् आक्रोशे गम्यमाने इति वक्तुं न शक्यते तत्र। अतः तत्र द्वित्वं भवत्येव। अतः पुत्रादिनी इत्यत्र द्वित्वं भवति तकारस्य। पुत्रादिनी त्वमसि पुत्रादिनी सर्पिणी इति कथ्यते। एवम् अवगतं खलु? एवम् अनन्तरं वक्ति तत्परे च इति। तत्परे च, तत्परे च इत्युक्ते अयमभिप्रायः। तत्परे च अर्थात् पुत्रादिनी इति शब्दस्य परे, पुत्रशब्दस्य पुत्रादिनी इति शब्दस्य परे विद्यमाने अपि तदापि द्वित्वं न भवति इति वक्ति। अर्थात् पुत्रपुत्रादिनी त्वमसि पापे इति। पुत्रपुत्रादिनी त्वमसि पापे इति। तथा च तत्परे इत्युक्ते पुत्रादिनी शब्दे, पुत्रशब्दस्य पुत्रादिनी शब्दे परे न द्वेस्तः, आक्रोशे गम्यमाने। तथैव इदानीम् उदाहरणं भवति, पुत्रपुत्रादिनी त्वमसि पापे इति। पुत्रपुत्रादिनी त्वमसि पापे इत्यत्र इदानीं पश्यतु, काचन पितामही वर्तते। पितामही
पितामही तावत् किं करोति पौत्रं पौत्रं भत्सयति पौत्रं यदा भत्सयति तदा पुत्रः आगत्य तां प्रति वदति पुत्रपुत्रादीनि त्वमसि पापे कुतः पुत्रपुत्रादीनि भवत्याः पुत्रः अहं मम पुत्रः एषः भवत्याः पौत्रः वर्तते तं सदापि भत्सनं करोति किं तस्य भक्षणमेव करोति वा भवती इति मनसि तादृश आक्रोशं स्वीकृत्य सः वदति आक्रोशेन वदति तदा च पुत्रपुत्रादीनि त्वमसि पापे इति भवति तत्रापि द्वित्वं न भवति इत्यभिप्रायः तथा च पुत्रपुत्रादीनि इत्येव भवति तत्र तकारस्य द्वित्वं न भवति इति एवं अनन्तरं पुनरेकः वार्तिकः विद्यते वा हतजग्दयोः इति वा हतजग्दयोः पुत्रशब्दस्य हतशब्दे परे अथवा जग्दशब्दे परे च द्वित्वं विकल्पतया भवति इति वैकल्पिकं द्वित्वं भवति इत्यभिप्रायः तथा च तत्र किं भवति वा हतजग्दयोः हतशब्दे जग्दशब्दे च परे पुत्रशब्द अवयवस्य यरः द्वित्वं वा स्यात् इत्यभिप्रायः तकारद्वित्वे तकारस्य यदि द्वित्वं भवति पुत्रहति इति पुत्रहति इत्यवस्थायां तत्र तकारस्य द्वित्वं भवति न भवति चेत् तत्र तकारस्य द्वित्वं न भवति एकतकारः भवति चेत् द्वितकारं रूपम् इति एवं जग्धी इत्यत्रापि तथैव एवञ्च पुत्रजग्धी पुत्रजग्धी इति रूपद्वयं भवति इत्यभिप्रायः एवं तत्र यद्यपि तत्र हतजग्दयोः इति हतशब्दे परे जग्धशब्दे परे द्वित्वम् इति उक्तवन्तः विकल्पद्वित्वम् इति परन्तु उदाहरणे तावत् किम् उक्तवन्तः हति जग्धी इति जग्धी स्त्रीलिङ्गशब्दस्य ग्रहणं कृतवन्तः तत्र दृश्यते खलु तथा च यद्यपि पुत्रहतः इति हतशब्दे परे द्वित्वं विकल्पः इति उक्तवन्तः तत्र स्त्रीलिङ्गशब्दः वर्तते खलु इति चेत् तत्र वक्ति पुत्रघात साहसस्य अर्थात् तादृशपुत्रघातसाहसस्य स्त्रीषु एव सम्भवात् स्त्रीलिङ्गस्य उदाहरणम् अत्र उक्तम् पुत्रघातसाहसस्य अत्र तादृशसाहसः स्त्रीषु एव सामान्यतया भवति इति नियमः अतः स्त्रीलिङ्गशब्दस्य उदाहरणम् उक्तवन्तः तत्र पुत्रघातसाहसस्य स्त्रीषु सम्भवात् स्त्रीलिङ्गमेव अत्र उदाहृतम् इति ज्ञातव्यम् इत्यभिप्रायः एवम् अनन्तरं सूत्रं वक्ति त्रिप्रभृतिषु शाकटायनस्य इति त्रिप्रभृतिषु शाकटायनस्य अत्र सूत्रस्य अयमभिप्रायः त्र्यादिषु वर्णेषु संयुक्तेषु वा द्वित्वम् इति त्र्यादिषु अत्र यद्यपि द्वित्वं तावत् वा द्वित्वम् इति वक्ति त्र्यादिषु संयुक्तेषु अर्थात् वर्णत्रयस्य संयोगः अपेक्षितः वर्णत्रयस्य संयोगः अपेक्षितः तथा च यत्र
त्रिचतुरादिषु हल्सु संयुक्तेषु आद्यस्य अचः परस्य यरः द्वित्वं शाकटायनमते भवति। मतान्तरे तु मतान्तरे नाम महर्षि पाणिन्याचार्यस्य मते तावत् मतान्तरे तावत् न भवति इत्यभिप्रायः। अस्य उदाहरणं भवति इन्द्रः राष्ट्रम् इति। अत्र पश्यतु इन्द्रः इत्यत्र इ इति अज्वर्णः अचपरस्य अच्वर्णात् परस्य त्रयादिषु अर्थात् त्रयादिषु नाम त्रिचतुर्षु चतुरादिषु हल्सु संयुक्तेषु अत्र इन्द्रः इत्यत्र नकार दकार रेपः इति नकार दकार रेपयोः सत्वात् रेपाणां संयुक्त वर्णानां सत्वात् तत्र आद्यस्य अर्थात् यरः अर्थात् नकारस्य द्वित्वं भवति इत्यभिप्रायः। तथा च शाकटायनमते द्वित्वं भवति। अन्येषां मते अर्थात् महर्षि पाणिन्याचार्याणां मते न भवति इत्यभिप्रायः। अतः तत्र न भवति। यद्यपि महर्षि पाणिन्याचार्याणां मते अपि द्वित्वं भवत्येव मतान्तरे इति स्वीकरोतु। मतान्तरे अन्ये केऽपि सन्ति चेत् तेषां मतान्तरे द्वित्वं न भवति इत्यभिप्रायः। तथा च द्वित्वे सति द्विनकारम् एकं रूपं द्वित्वाभावे एकनकारम् एकं रूपम् इति। एवमेव राष्ट्रम् इत्यत्रापि राष्ट्रम् इत्यस्ति। राष्ट्रम् इत्यत्र शकारस्य द्वित्वे अचपरस्य यरः द्वे अर्थात् त्रिवर्णानां संयोगः वर्तते। अत्र त्रिवर्णानां संयोगस्य सत्वात् अर्थात् शकार टकार रेप एतेषां वर्णानां संयोगसत्वात् आद्यस्य वर्णस्य शकारस्य द्वित्वं भवति। यदा द्वित्वं भवति तदा राष्ट्रम् इति भवति। नो चेत् राष्ट्रम् इत्येव एकशकारं द्विशकारम् इति रूपद्वयं भवति इत्यभिप्रायः। एवमेव अनन्तरं सूत्रं वक्ति सर्वत्र शाकल्यस्य इति द्वित्वं न इत्यभिप्रायः। शाकल्यमते कुत्रापि द्वित्वं न भवति इत्यभिप्रायः। कुत्रापि द्वित्वं न भवति शाकल्यमते। अन्येषां मते तु भवत्येव इत्यभिप्रायः। तथा च द्वित्वं तस्य उदाहरणं ब्रह्मा इति कथयति। ब्रह्मा इत्यत्र अत्र तावत् विशेषः वर्तते। विशेषः नास्ति। ब्रह्मा इत्यस्ति तथा च तत्र द्वित्वं न भवति इत्युक्तवन्तः। अतः ब्रह्मा इत्यत्र हकारस्य द्वित्वं न भवति। अचपरस्य यरः नाम कस्य इदानीम् अयं विशेषः वर्तते। अत्र पश्यतु ब्रह्मा इत्यस्ति केन सूत्रेण द्वित्वं प्राप्तं वर्तते। तत्र ब्रह्मा इत्यत्र केन सूत्रेण द्वित्वं भवति? अनचिच इति सूत्रेण भवति इत्युक्ते तत्र किञ्चित् अवलोकनं करोतु। अचपरस्य यरः द्वे वास्तः इत्युक्तवन्तः। अचपरस्य यरः नाम अच ब्रह्मा इत्यत्र ब्र इत्यत्र रेपोत्तर अकारः तस्मात् परे विद्यमानवर्णः नाम हकारः। एवं खलु हकारः यर्वर्णेनान्तर्भवति। तथा च केन सूत्रेण प्राप्तं वर्तते तत्र?
केन सूत्रेण ज्ञायते? केन सूत्रेण तत्र ब्रह्मा इत्यत्र अनचिचा इति सूत्रेण न भवति, अपि च रेपहकाराभ्यां परस्य न भवति। ब्रह्मा इत्यत्र केन सूत्रेण प्राप्तम् इति ज्ञातव्यं। ममापि न स्मर्यते इदानीं। पश्यामः, अनन्तरं दृष्ट्वा वदामि। तत्र येन केनापि सूत्रेण प्राप्तं वर्तते तादृशद्वित्वं न भवति इति निषेधः कृतवन्तः इत्यभिप्रायः। एवम् अनन्तरं सूत्रं वर्तते दीर्घादाचार्याणाम् इति। दीर्घादाचार्याणां द्वित्वं न, दीर्घात् परे विद्यमानस्य यद्वित्वं प्राप्तं तन्न भवति इति। अनेन अर्थात आचार्याणां मते न भवति, अन्येषां मते भवति इत्येव अर्थः। दात्रं पात्रम् इत्यस्ति। दात्रम् इत्यत्र दकारोत्तर आकारः दीर्घः, पात्रम् इत्यत्रापि दीर्घः। तस्मात् परे विद्यमानस्य तकारस्य यद्यपि प्राप्तं वर्तते द्वित्वम् अनचिचसूत्रेण तन्न भवति इति। यदा भवति तदा द्वित्वमेव, एवम् अभिप्रायः। विकल्पः इत्येव अर्थः। एवम् अनन्तरं सूत्रं विद्यते अचोरहाभ्यां द्वे इति। अचोरहाभ्यां द्वे, अचपराभ्यां रेफहकाराभ्यां परस्य यरः द्वे वा स्तः इति। सूत्रस्य अभिप्रायः स्पष्टतया एव अवगन्तुं शक्यते। अत्र यरोनुनासिके इति सूत्रेण यरः इति षष्ट्यन्तम् अनुवर्तते, वा इत्यप्यनुवर्तते। एवञ्च अचः इति दिग्योगे पञ्चमी, अतः पञ्चमी विद्यमानत्वात् अचपरस्य इति तत्र वर्तते। यद्यपि रेपहकार इति अचोरहाभ्याम् इति द्विवचनं वर्तते इति कृत्वा तत्रापि द्विवचनस्य पञ्चमी, रेपहकाराभ्याम् इति पञ्चमी, तस्मात् परे इत्यर्थः। अर्थात् अचः परे रेपहकारौ भवितव्यौ, अनन्तरं यर्वर्णः, तथा च तस्य द्वित्वं भवति इत्यभिप्रायः। तथा अचपराभ्यां रेपहकाराभ्यां परस्य यरः द्वे वा स्तः इति। उदाहरणं हर्यनुभवः इति। हरि अनुभवः इति यदा यण्कार्यं भवति तदा हर्यनुभवः इति भवति। हर्यनुभवः इत्यत्र हकारोत्तर अकारः वर्णः अज्वर्णः वर्तते, ततः परे रेपः वर्तते, ततः परे यकारः यर्वर्णः वर्तते इति कृत्वा तस्य यकारस्य यदि द्वित्वं भवति तर्हि किं भवति, तदा हर्यनुभवः इति रूपं भवति। यदा यकारस्य द्वित्वं न भवति एकयकारम् एकं रूपं भवति इत्यभिप्रायः। एवम् अनन्तरं सूत्रं श्वः पश्यामः। अद्य अलम् व्यासाय भवनाशाय श्रीशाय गुणनाशाय हृदयाय शुद्धविद्याय मध्वाय च नमो नमः। तपस्वाध्याय शुश्रूषा कृष्णपूजार्थं विश्वे समिष्टधर्मं परिव्राट चक्रवर्ती।